चतुर्दशोऽध्यायः श्रीभगवान् उवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्वेऽपि नोपजायन्ते प्रलयेनावृतन्ति च Thank you.
स्तुयो मित्रानि पक्षयो सर्वान्तरिक्षे योगेन सेवते सर्वगुणा सन्ति ब्रह्मभूयाय कल्पते ब्रह्मयोगी प्रतिष्ठानमस्य च शाश्वतस्य च धर्मस्य सूत्रस्यैकान्तिकस्य च ॐ तत्सत् इति श्रीमद्भगवद्गीतासुपनिषत्सूरब्रह्मविद्याय योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रुत्रयविभागयो नाम चतुर्दशोऽध्याय हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे हरे